आदित्यवन्नमसः परस्ताद् तमेवं विद्वानमृतैः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधाविजायते तस्य हीना प्रजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्यः ददति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मण्यनयन्तः देवाग्रेतुब्रुवन्न यस्तेवं ब्राह्मणो विद्यात् तस्य देवाः सदोषेते हरीष्यते लक्ष्मीश्चन्द्रो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनुषाणा अमं मनुषाणा सर्वं मनुषाणा वत्सय्योभावधीमहे वादियज्ञाय वादियज्ञपतये दैवी स्वस्तिरस्तः स्वस्तिर्मानुषेभ्यः ॐ दीर्घायुः सजं शन्नो अस्मद्यपदे शन्यतुष्मये ॐ शान्तिः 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 ॐ सहस्रसंसारं सुवर्णरजतस्वजा चन्द्रां हिरण्मये लक्ष्मी आन्दोस्फुटां हिरण्यप्राकारां मात्रां जगन्ति तर्पयन्ति तमे स्थितां चन्द्रां नवग्रहां यशदां ज्वलन्ति ज्येष्ठां लक्ष्मीर्माशयाम्यः अभोदेवसमर्थ्यञ्च सर्वान् निर्वदमे गृहात् ब्रह्मद्वारान्तराधरशान्तिष्टाङ्गरेषिणी ईश्वरेणुं सर्वभूतानां ग्रामिणोपत्रये श्रियं मम सत्ताममाको दिव्याजः सर्वमसीमहे सूताग्नं लोकवन्नरेणो मामालाकातरेणो लक्ष्मीर्मादिनी देवैतविश्वभाः असयस्तेश्वरपुत्रादेवता मानने पद्मरूपद्माक्षी पद्मसम्भवे अश्वदाय